श्रीगणेशाय नमः। अथ श्रीमहालक्ष्मी कवच विनियोगः। अस्य श्री महालक्ष्मी कवचमन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, महालक्ष्मीर्देवता, महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमाम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुर्वाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पातु करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही सखिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखां तेजस्विनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये। कवचेनावृताङ्गनां जनानां जयदा सदा मातेव सर्वसुखदा भवतो ममरेश्वरी। भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं। यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्री कुलदेवी स्तोत्रम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेव प्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्निमण्डलसम्भूतां राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्रीमहालक्ष्मी कुलदेव्यार्पणमस्तु। अथ श्री महालक्ष्मी कवचम् विनियोगः। अस्य श्री महालक्ष्मी कवचमन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, महालक्ष्मीर्देवता, महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच। समस्तकवचानां तु तेजस्वी कवचोत्तमाम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुर्वाच। महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः। चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच। शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा, चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा, घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी, मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी, स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी, बाहुद्वौ द्रविणी पातु करौ हरिवराङ्गना, वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी, कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका, कटिं च पातु वाराही सखिनी देवदेवता, ऊरू नारायणी पातु जानुनी चन्द्रसोदरी, इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता, नखां तेजस्विनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः, ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये। कवचेनावृताङ्गनां जनानां जयदा सदा, मातेव सर्वसुखदा भवत्व ममरेश्वरी। भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं, लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन्। नामत्रयमिदं जप्त्वा स याति परमां श्रियं, यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्री कुलदेवी स्तोत्रम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी, वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी, वेदमाता जगन्माता लोकमाता हितैषिणी, आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्, विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं, त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी, भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेव प्रियङ्करी बालानां हितकारिणी, कुलवृद्धिकरी माता त्राहि मां शरणागतं, चिदग्निमण्डलसम्भूतां राज्यवैभवकारिणी, प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं, त्वदीये कुले जातः त्वामेव शरणं गतः, त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना, पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे, सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं, कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत्, तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा, अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्रीमहालक्ष्मी कुलदेव्यार्पणमस्तु। अथ श्रीमहालक्ष्मी कवचम्। विनियोगः। अस्य श्री महालक्ष्मी कवचमन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, महालक्ष्मीर्देवता, महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच। समस्तकवचानां तु तेजस्वी कवचोत्तमाम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुर्वाच। महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः। चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच। शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा, चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा, घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी, मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी, स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी, बाहुद्वौ द्रविणी पातु करौ हरिवराङ्गना, वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी, कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका, कटिं च पातु वाराही सखिनी देवदेवता, ऊरू नारायणी पातु जानुनी चन्द्रसोदरी, इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता, नखां तेजस्विनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः, ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये। कवचेनावृताङ्गनां जनानां जयदा सदा, मातेव सर्वसुखदा भवतो ममरेश्वरी। भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं, लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन्। नामत्रयमिदं जप्त्वा स याति परमां श्रियं, यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्री कुलदेवी स्तोत्रम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी, वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी, वेदमाता जगन्माता लोकमाता हितैषिणी, आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्, विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं, त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी, भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेव प्रियङ्करी बालानां हितकारिणी, कुलवृद्धिकरी माता त्राहि मां शरणागतं, चिदग्निमण्डलसम्भूतां राज्यवैभवकारिणी, प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं, त्वदीये कुले जातः त्वामेव शरणं गतः, त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना, पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे, सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं, कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत्, तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा, अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्रीमहालक्ष्मी कुलदेव्यार्पणमस्तु। अथ श्रीमहालक्ष्मी कवचम् विनियोगः। अस्य श्री महालक्ष्मी कवचमन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, महालक्ष्मीर्देवता, महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच। समस्तकवचानां तु तेजस्वी कवचोत्तमाम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुर्वाच। महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः। चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच। शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा, चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा, घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी, मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी, स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी, बाहुद्वौ द्रविणी पातु करौ हरिवराङ्गना, वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी, कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका, कटिं च पातु वाराही सखिनी देवदेवता, ऊरू नारायणी पातु जानुनी चन्द्रसोदरी, इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता, नखां तेजस्विनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः, ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये। कवचेनावृताङ्गनां जनानां जयदा सदा, मातेव सर्वसुखदा भवतो ममरेश्वरी। भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं, लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन्। नामत्रयमिदं जप्त्वा स याति परमां श्रियं, यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्री कुलदेवी स्तोत्रम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी, वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी, वेदमाता जगन्माता लोकमाता हितैषिणी, आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्, विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं, त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी, भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेव प्रियङ्करी बालानां हितकारिणी, कुलवृद्धिकरी माता त्राहि मां शरणागतं, चिदग्निमण्डलसम्भूतां राज्यवैभवकारिणी, प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं, त्वदीये कुले जातः त्वामेव शरणं गतः, त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना, पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे, सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं, कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत्, तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा, अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्रीमहालक्ष्मी कुलदेव्यार्पणमस्तु। अथ श्रीमहालक्ष्मी कवचम् विनियोगः। अस्य श्रीमहालक्ष्मी कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमाम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुर्वाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पातु करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही सखिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखां तेजस्विनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये। कवचेनावृताङ्गनां जनानां जयदा सदा मातेव सर्वसुखदा भवतो ममरेश्वरी। भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं। यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्री कुलदेवी स्तोत्रम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेव प्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्निमण्डलसम्भूतां राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्रीमहालक्ष्मी कुलदेव्यार्पणमस्तु। अथ श्रीमहालक्ष्मी कवचम् विनियोगः। अस्य श्री महालक्ष्मी कवचमन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, महालक्ष्मीर्देवता महालक्ष्मीप्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमाम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुर्वाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पातु करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही सखिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखां तेजस्विनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये। कवचेनावृताङ्गनां जनानां जयदा सदा मातेव सर्वसुखदा भवतो ममरेश्वरी। भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं। यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्री कुलदेवी स्तोत्रम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेव प्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्निमण्डलसम्भूतां राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्रीमहालक्ष्मी कुलदेव्यार्पणमस्तु। अथ श्रीमहालक्ष्मी कवचम् विनियोगः। अस्य श्रीमहालक्ष्मी कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमाम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुर्वाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पातु करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही सखिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखां तेजस्विनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये। कवचेनावृताङ्गनां जनानां जयदा सदा मातेव सर्वसुखदा भवत्वममरेश्वरी। भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं। यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्री कुलदेवी स्तोत्रम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेव प्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्निमण्डलसम्भूतां राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्रीमहालक्ष्मी कुलदेव्यार्पणमस्तु। अथ श्रीमहालक्ष्मी कवचम् विनियोगः। अस्य श्रीमहालक्ष्मी कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच। समस्तकवचानां तु तेजस्वी कवचोत्तमाम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुर्वाच। महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः। 14 लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच। शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पातु करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही सखिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखां तेजस्विनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये। कवचेनावृताङ्गनां जनानां जयदा सदा मातेव सर्वसुखदा भवतो ममरेश्वरी। भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं। यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्री कुलदेवी स्तोत्रम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेवप्रियङ्करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्निमण्डलसम्भूतां राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्रीमहालक्ष्मी कुलदेव्यार्पणमस्तु। अथ श्रीमहालक्ष्मी कवचम् विनियोगः। अस्य श्री महालक्ष्मी कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच। समस्तकवचानां तु तेजस्वी कवचोत्तमाम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुर्वाच। महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः। चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच। शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा। चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा। घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी। मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी। स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी। बाहुद्वौ द्रविणी पातु करौ हरिवराङ्गना। वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी। कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका। कटिं च पातु वाराही सखिनी देवदेवता। ऊरू नारायणी पातु जानुनी चन्द्रसोदरी। इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता। नखां तेजस्विनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः। ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये। कवचेनावृताङ्गनां जनानां जयदा सदा। मातेव सर्वसुखदा भवत्वममरेश्वरी। भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं। लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन्। नामत्रयमिदं जप्त्वा स याति परमां श्रियं। यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्री कुलदेवी स्तोत्रम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी। वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी। भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेव प्रियङ्करी बालानां हितकारिणी। कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्निमण्डलसम्भूतां राज्यवैभवकारिणी। प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत्। तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्रीमहालक्ष्मी कुलदेव्यार्पणमस्तु। अथ श्रीमहालक्ष्मी कवचम् विनियोगः। अस्य श्री महालक्ष्मी कवचमन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, महालक्ष्मीर्देवता, महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच। समस्तकवचानां तु तेजस्वी कवचोत्तमाम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुर्वाच। महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः। चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच। शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा। चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा। घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी। मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी। स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी। बाहुद्वौ द्रविणी पातु करौ हरिवराङ्गना। वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी। कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका। कटिं च पातु वाराही सखिनी देवदेवता। ऊरू नारायणी पातु जानुनी चन्द्रसोदरी। इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता। नखां तेजस्विनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः। ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये। कवचेनावृताङ्गनां जनानां जयदा सदा। मातेव सर्वसुखदा भवतो ममरेश्वरी। भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं। लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन्। नामत्रयमिदं जप्त्वा स याति परमां श्रियं। यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्री कुलदेवी स्तोत्रम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी। वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी। भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेव प्रियङ्करी बालानां हितकारिणी। कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्निमण्डलसम्भूतां राज्यवैभवकारिणी। प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत्। तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्रीमहालक्ष्मी कुलदेव्यार्पणमस्तु। अथ श्रीमहालक्ष्मी कवचम् विनियोगः। अस्य श्री महालक्ष्मी कवचमन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, महालक्ष्मीर्देवता, महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच। समस्तकवचानां तु तेजस्वी कवचोत्तमाम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुर्वाच। महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः। चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा। चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा। घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी। मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी। स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी। बाहुद्वौ द्रविणी पातु करौ हरिवराङ्गना। वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी। कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका। कटिं च पातु वाराही सखिनी देवदेवता। ऊरू नारायणी पातु जानुनी चन्द्रसोदरी। इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता। नखान् तेजस्विनी पातु सर्वाङ्गं करुणामयी। ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः। ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये। कवचेनावृताङ्गनां जनानां जयदा सदा। मातेव सर्वसुखदा भवत्वममरेश्वरी। भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं। लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन्। नामत्रयमिदं जप्त्वा स याति परमां श्रियं। यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। श्रीमहालक्ष्म्यार्पणमस्तु। अथ श्री कुलदेवी स्तोत्रम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी। वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी। भक्तानुग्रहकारिणी कुलदेवी नमोऽस्तु ते। महादेव प्रियङ्करी बालानां हितकारिणी। कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्निमण्डलसम्भूतां राज्यवैभवकारिणी। प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वत्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत्। तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। श्रीमहालक्ष्मी कुलदेव्यार्पणमस्तु।